Hare Krishna, everyone. We are learning Srimad Bhagavatam. We are learning 11th canto important verses. Today we will start from 11.11.18. All of you repeat after me. Om Namo Bhagavate Vasudevaya. ॐ नमो ॐ भगवते नमो भगवते भगवते वासुदेवाय। वासुदेवाय। Shabda Brahmani शब्दब्रह्मणि शब्दब्रह्मणि Nishnataha निष्णातः न निष्णायात् न निष्णायात् परे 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 यदि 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 श्रमः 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 तस्य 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 श्रम श्रम फलः फलः हि हि अधेनुम् अधेनुम् इव इव रक्षतः। रक्षतः। Let us see the translation. If through meticulous study one becomes expert in reading Vedic literature, but makes no endeavor to fix one's mind on the Supreme Personality of Godhead, then one's endeavor is certainly like that of a man who works very hard to take care of a cow that gives no milk. In other words, the fruit of one's laborious study of Vedic knowledge will simply be the labor itself. There will be no other tangible result. Let us learn the shloka. Shabda Brahmani Nishnataha शब्दब्रह्मणि ब्रह्मणि निष्णातः न निष्णायात् परे यदि न निष्णायात् परे यदि यदि श्रमस्तस्य श्रमफलः श्रमस्तस्य श्रमस्तस्य श्रमफलः ह्यधेनुम् इव रक्षतः। यदेनुम् इव रक्षतः। रक्षतः। Two lines. Shabda Brahmani Nishnataha न निष्णायात् परे यदि शब्दब्रह्मणि निष्णातः न निष्णायात् परे निष्णायात् परे यदि श्रमस्तस्य श्रमफलः ह्यधेनुम् इव रक्षतः। श्रमस्तस्य श्रमफलः श्रमफलः यदेनुम् इव रक्षतः। रक्षतः। पूरा श्लोक। शब्द ब्रह्मणि निष्णातः न निष्णायात् परे यदि श्रमस्तस्य श्रमफलः ह्यधेनुम् इव रक्षतः। शब्दब्रह्मणि ब्रह्मणि निष्णातः न निष्णातात् परे यदि श्रमस्य श्रमफले श्रमफलः यदेनुम् इव रक्षतः। यदेनुमपि रक्षतः। This is from chapter 11, the symptoms of conditioned and liberated living entities. Let us learn in the tune. This is in Anushtup Chandas. Shabda Brahmani Nishnataha शब्दब्रह्मणि निष्णातः Shabda Brahmani Nishnataha शब्दब्रह्मणि निष्णातः न निष्णायात् परे यदि न निष्णायात् परे यदि न निष्णायात् परे यदि न न निष्णायात् परे यदि श्रमस्तस्य श्रमफलः श्रमस्तस्य श्रमफलः श्रमस्तस्य श्रमफलः श्रमस्तस्य श्रमफलः यदेनुम् इव रक्षतः यदेनुम् इव रक्षतः। रक्षतः। ह्यधेनुम् इव रक्षतः। यदेनुम् इव रक्षतः। शब्दब्रह्मणि निष्णातः न निष्णायात् परे यदि। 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 श्रमस्तस्य श्रमफलः ह्यधेनुम् इव रक्षतः। यदेनुम् इव रक्षतः। श्रमस्तस्य श्रमफलः ह्यधेनुम् इव रक्षतः। श्रमस्तस्य श्रमफलः यदेनुम् इव रक्षतः। शब्दब्रह्मणि निष्णातः न निष्णायात् परे यदि। श्रमस्तस्य श्रमफलः ह्यधेनुम् इव रक्षतः। शब्दब्रह्मणि निष्णातः निष्णायात् परे यदि। श्रमस्तस्य श्रमफलः यदेनुम् इव रक्षतः। शब्दब्रह्मणि निष्णातः न निष्णायात् परे यदि। श्रमस्तस्य श्रमफलः यदेनुम् इव रक्षतः। शब्दब्रह्मणि निष्णातः न निष्णायात् परे यदि। श्रमस्तस्य श्रमफलः यदेनुम् इव रक्षतः। Next verse 11.14.20 from the chapter Lord Krishna explains the yoga system to Uddhava. So let us learn word by word. Na sadhayati न साधयति mam yogaha मां योगः न साङ्ख्यं न साङ्ख्यं धर्मः धर्मः उद्धव उद्धव न स्वाध्यायः न स्वाध्यायः तपः तपः त्यागः त्यागः यथा यथा भक्तिः भक्तिः मम मम ऊर्जिता। ऊर्जिता। Let us see the translation. My dear Uddhava, the unalloyed devotional service rendered to me by my devotees brings me under their control. I cannot thus be controlled by those engaged in mystic yoga, Sankhya philosophy, pious work, Vedic study, austerity, or renunciation. Let us learn the shloka line by line. Na sadhayati mam yogaha न साधयति न साङ्ख्यं धर्म उद्धव न साङ्ख्यं धर्म उद्धव न स्वाध्यायस्तपस्त्यागः न स्वाध्यायस्त्यागः यथा भक्तिर्ममोर्जिता यथा भक्तिर्ममोर्जिता। 2 line. न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता। यदा भक्तिर्ममोर्जिता। न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता। न न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता। ममोर्जितः। ममोर्जिता, जिताः नहीं, जिता only. ममोर्जिता। In the tune we will learn also in Anushtup Chandas. न साधयति मां योगः न साधयति मां योगः न साधयति मां योगः न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न साङ्ख्यं धर्म उद्धव न साङ्ख्यं धर्म उद्धव न साङ्ख्यं धर्म उद्धव न स्वाध्यायस्तपस्त्यागः न स्वाध्यायस्तपस्त्यागः न स्वाध्यायस्तपस्त्यागः न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता। यथा भक्तिर्ममोर्जिता। यथा भक्तिर्ममोर्जिता। यथा भक्तिर्ममोर्जिता। न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न साधयति साङ्ख्यं धर्म उद्धव न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता। न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता। न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता। न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता। न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता। न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता। न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता। न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता। आज सीखा हुआ श्लोक दोनों एक बार रिवीजन करेंगे। 11.11.18 शब्द ब्रह्मणि निष्णातः न निष्णायात् परे यदि श्रमस्तस्य श्रमफलः यदेनुम् इव रक्षतः। 11.14.20 न साधयति मां योगः न साङ्ख्यं धर्म उद्धव न स्वाध्यायस्तपस्त्यागः यथा भक्तिर्ममोर्जिता। All of you repeat after me. Hare Krishna Hare Krishna Hare Krishna Hare Krishna. Krishna Krishna Hare Hare. Krishna Krishna Hare Hare. Hare Rama Hare Rama. Hare Rama Hare Rama. Rama Rama Hare Hare. Rama.